आपका शत्रु काला पानी का शिकार हो जाएगा। भक्तों, यदि आपके साथ विश्वासघात हुआ है, यदि आपको बुरे सपने आते हैं, घर गृहस्थी चलाने में दिक्कत हो रही है, यदि सब कुछ करके देख लिया फिर भी काम नहीं बन रहा, तो यह अष्टकूट बगलामुखी मंत्र आज आपके लिए रामबाण सिद्ध होगा। एक समय की बात है जब ऋषि भृंगी ने अपने तप शक्ति को एकत्रित कर यज्ञ हवन कुंड में आहुति देना आरंभ किया। तब माता बगलामुखी प्रसन्न होकर उस ऋषि को एक ऐसा वरदान दिया जिससे वे लोगों का कल्याण कर सके। एक ऐसी मंत्र शक्ति जिससे मनुष्य के जीवन में व्याप्त काला घना अंधेरा को मिनटों में दूर किया जा सके। परंतु जैसे जैसे समय बीतता गया, यह शक्ति भी गुरु परंपरा के माध्यम से लोगों का कल्याण करता चला गया। कहा जाता है कि आज भी इस महाशक्तिशाली बगला मंत्र का प्रयोग कुछ ही गिने चुने लोग कर रहे हैं। आपने देखा होगा कि हमारे भारत भूमि में कुछ ऐसे लोग हैं जिन्हें किसी भी चीज की कमी नहीं है। स्वर्ग लोक के समान हर प्रकार की सुख सुविधा उनके पास है, जिनका हम कल्पना भी नहीं कर सकते। विशेष सूत्रों एवं अनुसंधानों से ज्ञात हुआ है कि ऐसे लोगों के पास कुछ ऐसी दिव्य शक्ति है जिसकी सहायता से ये जो चाहे पा सकते हैं। और ये भी कहा जाता है कि इस मंत्र का श्रवण हर कोई नहीं कर पाता, केवल जिस पर माता बगलामुखी की विशेष कृपा होती है वही इंसान इसे पूरा चला पाता है। और जो भी ऐसा कर पाता है, ऐसे जातक के जीवन से शत्रु, भूत प्रेत, देवताओं और निशाचर शक्ति का प्रकोप सब पलक झपकते गायब हो जाते हैं। यदि आप बिना कुछ किए ही परिणाम चाहते हैं, कम मेहनत में सफल होना चाहते हैं, तो एक बार प्रयास करके देखो। हो सकता है कि अगला भाग्यशाली मानव आप ही हो जिसे माता बगलामुखी ने स्वयं चुना हो। बस सामने एक दिया रखकर इस मंत्र को 14 बार चला देना। क्रम पूरा होते ही जैसे ही दिया अपने आप प्रज्वलित होगा, वैसे ही शत्रु के जीवन का दिया हमेशा के लिए बुझ जाएगा। तो चलिए माता को अपनी इच्छा बतलाकर इस मंत्र का श्रवण कर लेते हैं। ॐ कर्फट अष्टकूट बगलामुखी अष्टांग सुतल विग्रह नमः। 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 ॐ कर्फट अष्टकुट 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 बगलामुखी अष्टांग सुतल विग्रह नमः। ॐ कर्फट अष्टकूट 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 बगलामुखी अष्टांग सुतल विग्रह नमः। ॐ कर्फट अष्टकुट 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 बगलामुखी अष्टांग सुतल विग्रह नमः। ॐ कर्फट अष्टकूट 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 बगलामुखी अष्टांग सुतल विग्रह नमः।